भवति न कश्चित् मां न जानाति मह्यम् अनेकानि दलानि सन्ति अनयोः दलयोः अतीव शोभयुक्तः एव मम वर्णः पाडला एव अहं जले वसति मह्यं कुमुदम् अम्बुजं पद्मं पङ्कजम् इत्यादि अनेकानि नामेन अहं प्रसृत सूर्योदयसमये अहं विकसति सूर्योस्तमयसमये अहं सङ्कुचति अहं दिशासमये प्रसरति प्रभासमये सङ्कुचति मम वर्णः श्वेतवर्णः अहं रक्तपुष्पं मम वर्णः रक्तः अहम् अतीव सुगन्धपूरितः पुष्पमेव स्नेहस्य प्रतीकरूपेण मम पुष्पं कल्पते अहं पुष्पाणां राज्ञी इति प्रसिद्धा अहं पाडलं मम वर्णं पाडलं अतीव सुगन्धपूरितः पुष्पमेव नयनमन आह्लादजनकम् एव मम रूपं पुष्पाणां राज्ञी इति प्रसिद्धा मम वर्णः श्वेतवर्णः हा सर्वे अतीव सुगन्धपूरिताः एव का मल्लिका मल्लिका हे मित्राणि अहम् आगच्छामि सर्वे कुशलः वा मल्लिका अतीव सुन्दरी एव मम शोभस्य कारणात् महिलाः केशोदारयेत सर्वे विस्मिता सुगन्ध पुष्पः एव मह्यं सौरभं नास्ति किन्तु अलङ्कारं करोति औषधवस्तूनां साकं मम पुष्पम् उपयोक्तुं शक्यते एतत् कारणात् अहं सन्तुष्टः एव सूर्यः उदयति हे सूर्यकान्ति भवतेः मित्रं यः आगच्छति अहो मनोहर उद्यानं बहुवर्णानि पुष्पाणि कुत्र गच्छसि? पानार्थं गच्छामि